डाटाबेस एंड वैलिडेशन इति प्रशिक्षणार्थं भवद्भ्यः स्वागतम्। अस्मिन् प्रशिक्षणे डाटाबेस इत्यनेन सह संवादं फील्ड्स् इत्येषां वैलिडेशन करणं च वयं ज्ञास्यामः। अत्र अस्माभिः उबुन्तु वर्जन 12.04 नेटबीन्स IDE 7.3 JDK 1.7 फायरफॉक्स वेब ब्राउजर 21.0 च उपयुज्यन्ते। भवन्तः भवदभीष्टं किमपि वेब ब्राउजर उपयोक्तुम् अर्हन्ति। एतस्य प्रशिक्षणस्य अनुसरणाय जावा सर्वलेट्स् JSP एतेषां प्राथमिकज्ञानस्य नेटबीन्स IDE तः MySQL डाटाबेस प्रति सम्पर्कस्य डेटाबेस टेबल्स् इत्यनयोः निर्माणस्य च परिचयः भवद्भ्यः भवेत्। नो चेत् सम्बद्ध ट्युटोरियल् प्राप्त्यै कृपया अस्माकं वेबसाइट सम्पर्कं कुर्वन्तु। अधुना वयं नेटबीन्स IDE प्रति गच्छामः। मया MySQL सर्वर आरब्धम् अस्ति। अस्मिन् मया लाइब्रेरी नामकं किञ्चन डाटाबेस निर्मितम् अस्ति। अस्मिन् मया यूजर नामकम् एकं टेबल निर्मितम् अस्ति। मया एतावता टेबल अन्तः कानिचन वेल्यूस् निक्षिप्तानि सन्ति। तानि दर्शयामि। तदर्थं यूजर्स् इत्यत्र राइट क्लिक कृत्वा व्यू डाटा इत्यत्र क्लिक करोतु। अधः विद्यमानस्य आउटपुट बटन उपरि क्लिक करोतु। अत्र 15 यूजर्स् सन्ति इति वयं द्रष्टुं शक्नुमः। फर्स्ट नेम, सरनेम, एज, जेंडर, इमेल, यूजरनेम, पासवर्ड च वयं द्रष्टुं शक्नुमः। अधुना वयं JDBC ड्राइवर अथवा जावा डाटाबेस कनेक्टिविटी ड्राइवर इत्येतत् लोड करवाम। तदर्थं प्रोजेक्ट्स् टैब इत्यत्र क्लिक करोतु। लाइब्रेरीज़ इत्यत्र राइट क्लिक कृत्वा एड लाइब्रेरी इत्यत्र क्लिक करोतु। पश्चात् MySQL JDBC ड्राइवर इत्यत्र क्लिक करोतु। एड लाइब्रेरी इत्यत्र क्लिक करोतु च। एतेन JDBC ड्राइवर लोड क्रियते। यथा पूर्वम् अस्माभिः कृतं तथैव प्रोजेक्ट रन करवाम। अधुना यूजरनेम स्थले आर्या इति, पासवर्ड स्थले arya123 इति च टङ्कयतु। पश्चात् साइन इन इत्यत्र क्लिक करोतु। सक्सेस ग्रीटिंग पेज द्रष्टुं शक्नुमः। लॉग आउट कर्तुं हियर इत्यत्र क्लिक करोतु। अधुना IDE इत्यत्र गच्छामः। ग्रीटिंग सर्वलेट डॉट जावा प्रति गच्छामः। डू पोस्ट मेथड प्रति आगच्छतु। प्रथमं वयं गेट पैरामीटर उपयुज्य रिक्वेस्ट तः यूजरनेम पासवर्ड च प्राप्नुमः। पश्चात् JDBC कनेक्शन सम्बद्धं कोड पश्यामः। प्रथमं वयं कनेक्शन ऑब्जेक्ट, प्रिपेयर्ड स्टेटमेंट ऑब्जेक्ट, रिजल्ट सेट ऑब्जेक्ट चेति त्रयं नल इति इनिशियलाइज कृतवन्तः। पश्चात् अस्माकं प्रोग्राम इत्यस्मिन् वयं ड्राइवर रजिस्टर कुर्मः। पश्चात् वयं डाटाबेस इत्येतत् प्रति सम्पर्कनिर्माणं कुर्मः। तदनन्तरं वयं कनेक्शन ऑब्जेक्ट उपरि प्रिपेयर स्टेटमेंट मेथड इत्येतं एक्जिक्यूट कुर्मः। यूजर्स् टेबल तः उपयोक्तॄणां विवरणं प्राप्तुं क्वेरी दद्मः। यूजरनेम, पासवर्ड च यत् फॉर्म मध्ये लिखितं तत् समानम् अस्ति वा इति वयं परीक्षणं कुर्मः। डाटाबेस इत्यत्र स्थितं प्रत्येकं फील्ड प्रश्नार्थकचिह्नेन निर्दिष्टम् अस्ति। प्रश्नचिह्नस्थले वैल्यूस् पूरणाय वयं setString इति मेथड एक्जिक्यूट कुर्मः। एतत् वयं प्रिपेयर्ड स्टेटमेंट ऑब्जेक्ट उपयुज्य कुर्मः। पश्चात् वयं प्रिपेयर्ड स्टेटमेंट नामकस्य ऑब्जेक्ट उपरि एक्जिक्यूट क्वेरी इति मेथड एक्जिक्यूट कुर्मः। वयं रिजल्ट सेट ऑब्जेक्ट इत्यत्र फलितांशं संगृह्णीमः। यशस्वितया लॉगिन् करणाय सक्सेस ग्रीटिंग पेज प्रदर्शयामः। एतदर्थं वयं रिक्वेस्ट डिस्पैचर इंटरफेस इत्यस्य उपयोगं कुर्मः। रिक्वेस्ट इत्यत्र रिक्वेस्ट डिस्पैचर ऑब्जेक्ट प्राप्त्यर्थं वयं गेट रिक्वेस्ट डिस्पैचर मेथड इत्यस्य उपयोगं कुर्मः। तत्पश्चात् रिक्वेस्ट डिस्पैचर ऑब्जेक्ट इत्यत्र फॉरवर्ड मेथड इत्यस्य उपयोगं कुर्मः। एवं वयं सक्सेस ग्रीटिंग डॉट JSP प्रति फॉरवर्ड कुर्मः। अधुना स्लाइड्स् प्रति आगच्छन्तु। रिक्वेस्ट डिस्पैचर इंटरफेस विषये किञ्चित् अवगच्छामः। एतत् किञ्चन इंटरफेस अस्ति यत् अन्यत् सम्पन्मूलं प्रति विज्ञापनप्रेषणाय सौविध्यं कल्पयति। HTML सर्वलेट अथवा JSP इत्येतेषु सम्पन्मूलं यत् किमपि भवितुम् अर्हति। IDE इत्यत्र प्रत्यागच्छामः। सक्सेस ग्रीटिंग डॉट JSP प्रति आगच्छामः। अत्र वयं यू हैव सक्सेसफुली लॉग्ड इन इति यशस्विता सन्देशं दर्शयन्तः स्मः। ब्राउजर प्रति आगच्छतु। डाटाबेस मध्ये अस्माभिः न संगृहीतं किमपि यूजरनेम, पासवर्ड च टङ्कयतु। तदर्थम् अहं यूजरनेम ABC इति, पासवर्ड च ABC123 इति च टङ्कयामि। साइन इन इत्यत्र क्लिक करोतु। तस्मिन्नेव पृष्ठे अस्माभिः
एरर् सन्देशः प्राप्तः इत्येतत् वयं द्रष्टुं शक्नुमः। प्लीज़ करेक्ट द फॉलोइंग एरर्स इन्वालिड यूजरनेम और पासवर्ड। अधुना अस्य कोड वयं पश्याम। तदर्थं IDE इत्यत्र प्रत्यागच्छाम। greetingservletजव प्रति गच्छतु। वेलिडेशन असाफल्यं भवति चेत् अस्माभिः एरर् सन्देशः दर्शनीयः। प्रथमम् अस्माभिः एरर् मेसेज लिस्ट इनिशियलाइज कृतमस्ति। सेट् एट्रिब्यूट्स् मेथड उपयुज्य रिक्वेस्ट स्कोप इत्यत्र एरर् मेसेजेस् नामकं वेरिएबल वयं सेट् कुर्मः। अत्र एरर् मेसेजेस् इति एट्रिब्यूट नाम अस्ति। वयं null इति स्ट्रिंग वेरिएबल ID इनिशियलाइज कृतवन्तः। पश्चात् वयं डेटाबेस मध्ये यूजर अस्ति वा इति परिशीलयामः। अस्ति चेत् वयं ID नामके वेरिएबल इत्यत्र तत् वेल्यू संगृह्णीमः। अन्यथा वयं इन्वालिड यूजरनेम और पासवर्ड इति एरर् सन्देशं एरर् मेसेजेस् आवल्यां योजयामः। एरर् मेसेजेस् आवली रिक्ता नास्ति चेत् वयं index.jsp इत्यत्र एरर् सन्देशान् प्रदर्शयामः। तदर्थम् अस्माभिः index.jsp इति रीडायरेक्ट् करणीयम्। रिक्वेस्ट डिस्पैचर उपयुज्य अन्यपृष्ठं प्रति रीडायरेक्ट् कथं करणीयम् इति वयं एतावता एव दृष्टवन्तः। एक्सेप्शन सन्दर्भाणां निर्वहणाय ट्राई कैच ब्लॉक इत्यस्मिन् वयं एतत् कोड योजितवन्तः इति लक्ष्यताम्। अधुना index.jsp मध्ये एरर् मेसेजेस् इति वेरिएबल कथं प्राप्तव्यम् इति वयं पश्यामः। प्रथमं वयं एरर् मेसेजेस् एट्रिब्यूट इत्यस्य वेल्यू प्राप्नुमः। अभ्यर्थनद्वारा गेट एट्रिब्यूट मेथड उपयुज्य एतत् क्रियते। लक्ष्यताम् यत् वयम् अत्र जावा कोड योजितवन्तः। ओपनिंग टैग यत् लेस देन् साइन परसेंटेज साइन अनन्तरं क्लोजिंग टैग यच्च परसेंटेज साइन एंड ग्रेटर देन् साइन इत्येतयोः अन्तः एषः कोड विभागः स्क्रिप्टलेट इति कथ्यते। अत्र जावा कोड अस्ति यच्च प्रतिवारं यदा JSP इन्वोक् क्रियते तदा एक्जिक्यूट भवति। एरर् मेसेजेस् वेल्यू null नास्ति चेत् वयम् एतं सन्देशं प्रदर्शयामः। प्लीज़ करेक्ट द फॉलोइंग एरर्स। तत्पश्चात् वयं एरर् मेसेजेस् आवल्याम् इटरेट् कुर्मः। अनन्तरं वयम् आवलीरूपेण एरर् मेसेजेस् प्रदर्शयामः। index.jsp मध्ये वयम् एरर् मेसेजेस् एवं रीत्या दर्शयामः। अधुना डाटाबेस मध्ये उपयोक्ता कथं योजनीयः इति पश्यामः। डाटाबेस इत्यस्मिन् उपयोक्तुः योजनात् पूर्वम् अस्माभिः यूजर टेबल निमित्तं किञ्चन मॉडेल निर्मातव्यं भवति। अधुना मॉडेल नाम किम् इति पश्यामः। किञ्चन मॉडेल एतान् प्रतिनिधत्ते। सॉफ्टवेयर एप्लिकेशन इत्यस्मिन् आधारभूतं डाटा इत्यस्य लॉजिकल स्ट्रक्चर इत्येतं एट्रिब्यूट्स् इत्यनेन सह जावा क्लास इत्येतं तेषां निमित्तं सेटर्स् गेटर्स् च एवं रीत्या मॉडेल इत्येतं वयं प्रत्येकम् एट्रिब्यूट इत्यस्य स्थाने सम्पूर्णरूपेण परिगणयितुं शक्नुमः। नेटबीन्स IDE इत्यत्र प्रत्यागच्छतु। मया एतावता एव user.java नामकं किञ्चन मॉडेल रचितमस्ति। लक्ष्यताम् यत् अस्माभिः org.spokentutorial.model इति पैकेज अन्तः एतत् जावा क्लास रचितमस्ति। फर्स्ट नेम, सरनेम, एज, जेंडर, इमेल, यूजरनेम, पासवर्ड च इत्येतानि एट्रिब्यूट्स् अस्माभिः प्राप्तानि सन्ति। तान् वयं लुप्तमूल्यैः इनिशियलाइज कृतवन्तः स्मः। पश्चात् अस्माभिः सह किञ्चन पैरामीटराइज्ड कंस्ट्रक्टर अस्ति। अस्माभिः सह डिफॉल्ट कंस्ट्रक्टर अपि अस्ति। अथ वयं गेट फर्स्ट नेम मेथड निरूपयामः। सेट फर्स्ट नेम मेथड अपि निरूपयामः। तथैव वयं प्रत्येकम् एट्रिब्यूट्स् इत्यस्मिन् सेट गेट इत्येतत् मेथड द्वयं निरूपयामः। ब्राउज़र प्रति आगच्छतु। इदानीं रजिस्टर कर्तुं हियर इति लिंक उपरि क्लिक करवाम। रजिस्ट्रेशन पेज इत्यस्मिन् सर्वेषु स्थानेषु टङ्कयतु। तदनन्तरं add user इत्यत्र क्लिक करोतु। वयं add user success पृष्ठं प्राप्नुमः। एतं सन्देशं वयं प्राप्नुमः। Your request to add हर्षिता was successful। अत्र अस्माभिः हर्षिता इति यूजरनेम दत्तमस्ति। अधुना एतत् कथं कृतम् इति वयं पश्यामः। तदर्थं पुनः IDE प्रति गच्छतु। add user servlet.java इत्यत्र गच्छतु। अत्र यथा अस्माभिः greetingservlet.java इत्यत्र क्रमः अनुसृतः तथैव अस्ति। प्रथमं वयं गेट पैरामीटर मेथड उपयुज्य फॉर्म पैरामीटर्स् प्राप्नुमः। व्यक्तिगत एट्रिब्यूट्स् इत्येतैः सह यूजर मॉडेल इत्यस्य इन्स्टेन्स् रूपेण वयं यूजर नामकं वेरिएबल इत्येतं इनिशियलाइज कुर्मः। वयं सेट एट्रिब्यूट मेथड उपयुज्य
वेरिएबल यूजर इत्येतं रिक्वेस्ट स्कोप इत्यत्र स्थापयामः फॉर्म पूरणसमये दोषाः न सन्ति चेत् वयं यूजर टेबल मध्ये मूल्यानां पूरणार्थं क्वेरी इत्येतं एक्जिक्यूट कुर्मः अनन्तरं वयं सक्सेस यूजर पृष्ठं प्रति फॉर्वर्ड कुर्मः अधुना वयं successuser.jsp प्रति आगच्छामः प्रथमं वयं user.java आयापितवन्तः कोड मध्यस्थं एतत् वाक्यं जेएसपी इत्यस्मिन् डायरेक्टिव इति कथ्यते एकं जेएसपी डायरेक्टिव ओपनिंग टैग लेस देन् चिह्नं परसेंटेज चिह्नं @ चिह्नं च इत्येतैः आरभ्यते क्लोजिंग टैग परसेंटेज चिह्नं ग्रेटर देन् चिह्नं इत्यनेन समाप्यते च एतत् पेज डायरेक्टिव अस्ति पेज डायरेक्टिव मध्ये सर्वेषाम् आयापित पैकेजेस् इत्येषाम् आवलिः भवति वयं एट्रिब्यूट यूजर इत्यस्य मूल्यं प्राप्नुमः तच्च यूजर ऑब्जेक्ट रूपेण संगृह्णीमः तत्पश्चात् अत्र वयं यशस्विता सन्देशं पश्यामः अत्र वयं पुनः यूजर नेम प्राप्तवन्तः स्मः वयं रिक्वेस्ट ऑब्जेक्ट इत्यत्र गेट यूजर नेम मेथड उपयुक्तवन्तः स्मः एतत् वयं स्क्रिप्टलेट टैग्स उपयुज्य कृतवन्तः स्मः अधुना ब्राउज़र इत्यत्र प्रत्यागच्छामः डेटाबेस मध्ये एतावता एव उपस्थितम् उपयोक्तारं योजयितुं वयं प्रयत्नं कुर्मः अतः अहं हर्षिता इति योजयितुं पुनः प्रयत्नं करोमि वयम् एवम् एकम् एरर सन्देशं प्राप्नुमः प्लीज करेक्ट द फॉलोइंग एरर्स डुप्लिकेट एंट्री हर्षिता फॉर की यूजर नेम इदानीं वयं कस्यचित् यूजर निमित्तं पुनः रजिस्टर कुर्मः अत्र मया इदानीं फॉर्म पूरितम् अस्ति एज इति फील्ड मध्ये मया कश्चन दोषः कृतः अस्ति मया योग्यायाः संख्यायाः स्थाने अब् इति टङ्कितम् अस्ति इदानीं add user इत्यत्र क्लिक् करोतु the age must be a positive integer इति वयं एरर सन्देशं प्राप्नुमः इत्येतत् वयं पश्यामः अधुना एतत् कथं कृतम् इति वयं पश्यामः IDE प्रति पुनः गच्छतु add user servlet.java उद्घाटयतु अत्रापि वयम् एकाम् एरर मेसेज आवलिं रचितवन्तः स्मः पश्चात् वयं set attribute मेथड उपयुज्य रिक्वेस्ट स्कोप इत्यत्र एरर मेसेज नामकं वेरिएबल सेट् कुर्मः तदनन्तरं वयं एज यूजर इत्येतत् इंटिजर रूपेण उद्घोषितवन्तः तच्च -1 इति इनिशियलाइज कृतवन्तः च ट्राई कैच ब्लॉक इत्यस्मिन् वयं पार्सेइंट मेथड उपयुक्तवन्तः स्ट्रिंग रूपेण काचित् संख्या इन्पुट इति दीयते चेत् एतत् इंटिजर संख्यां प्रतिददाति एवं एज फील्ड मध्ये वैलिड पॉजिटिव इंटिजर यथा स्यात् तथा अस्माभिः प्रमाणीक्रियते वैलिडेशन फेल भवति चेत् वयं एरर सन्देशं एरर मेसेजेस् आवल्यां योजयामः The age must be a positive integer एवं रूपेण वैलिड डाटा प्राप्त्यर्थम् अस्माभिः अन्यानि सर्वाणि फील्ड्स् वैलिडेट् करणीयानि एरर मेसेजेस् आवली रिक्ता नास्ति चेत् वयं adduser.jsp इत्यत्रैव एरर मेसेजेस् दर्शयामः रिक्वेस्ट डिस्पैचर उपयुज्य एतत् कथं करणीयम् इति एतावता वयं दृष्टवन्तः स्मः अधुना adduser.jsp प्रति आगच्छतु अत्रापि वयं प्रथमं user.java इम्पोर्ट् कृतवन्तः स्मः स्क्रिप्टलेट टैग्स इत्यस्मिन् वयं यूजर टाइप इत्यस्य किञ्चन ऑब्जेक्ट रचितवन्तः स्मः ततः वयं गेट एट्रिब्यूट मेथड उपयुज्य एरर मेसेजेस् एट्रिब्यूट मूल्यं प्राप्नुमः एतस्य मूल्यं null समानम् अस्ति वा इति वयं परिशीलयामः अस्य मूल्यं null नास्ति चेत् यथा index.jsp निमित्तं यथा अस्माभिः कृतं तथैव एरर सन्देशं दर्शयामः नो चेत् वयं यूजर मॉडेल उपयुज्य रिक्वेस्ट तः यूजर एट्रिब्यूट मूल्यं प्राप्नुमः पश्चात् अस्माकं समीपे फॉर्म अस्ति फॉर्म टैग मध्ये add user servlet नामकं एक्शन पोस्ट नामकं मेथड च अस्ति प्रथमं फील्ड फर्स्ट नेम इति यस्य इन्पुट टाइप टेक्स्ट नेम फर्स्ट नेम इति वैल्यू च user.getFirstName इति च अस्ति अत्र वयं फर्स्ट नेम इत्यस्य मूल्यं एम्प्टी स्ट्रिंग रूपेण इनिशियलाइज कुर्वन्तः स्मः तथैव भवद्भिः अन्य फील्ड्स् निमित्तम् अपि करणीयम् अस्माकं समीपे एकं सबमिट बटन अपि अस्ति यस्य मूल्यं adduser अस्ति एवं वयं adduser.jsp इत्यस्य फील्ड्स् वैलिडेट् कुर्मः भवद्भिः adduser पृष्ठे विविध एरर्स् परीक्षितुं शक्यते अधुना डेटाबेस मध्ये यूजर हर्षिता योजिता वा इति वयं पश्यामः तदर्थं यूजर्स् टेबल प्रति आगच्छतु अत्र वयं द्रष्टुं शक्नुमः यत् डेटाबेस मध्ये हर्षिता योजिता अस्ति इति
अस्मिन् प्रशिक्षणे वयं डेटाबेस कनेक्टिविटी फील्ड वैलिडेशन च ज्ञातवन्तः स्मः स्पोकन ट्युटोरियल प्रकल्पस्य विषये अधिकविवरणार्थम् अस्मिन् लिंक मध्ये लभ्यमानं वीडियो पश्यन्तु अयं स्पोकन ट्युटोरियल प्रकल्पस्य सारांशः अस्ति यदि भवतां सविधे उत्तमं बैंडविड्थ नास्ति तर्हि भवन्तः अवरोप्य द्रष्टुम् अर्हन्ति स्पोकन ट्युटोरियल प्रकल्पगणः एतत् उपयुज्य कार्यशालाः चालयति ऑनलाइन परीक्षासु उत्तीर्णेभ्यः प्रमाणपत्राणि ददाति अधिकविवरणार्थं कृपया contact@spoken-tutorial.org प्रति लिखन्तु स्पोकन ट्युटोरियल प्रकल्पः टॉक टू ए टीचर परियोजनायाः कश्चन भागः अस्ति एतत् भारतसर्वकारस्य MHRD अधीने विद्यमानस्य राष्ट्रिय साक्षरता मिशन इत्यस्य ICT माध्यमद्वारा समर्थितम् अस्ति अस्याः संस्थायाः विषये अधिकविवरणम् अत्र उपलभ्यते spoken-tutorial.org/nmeict-intro लाइब्रेरी मैनेजमेंट सिस्टम इत्येतत् कॉर्पोरेट सोशल रिस्पान्सिबिलिटी प्रोग्राम द्वारा प्रमुख सॉफ्टवेयर MNC इत्यस्य योगदानम् अस्ति एतत् स्पोकन ट्युटोरियल निमित्तं तैः विषयस्य समर्थनमपि कृतमस्ति अस्याः प्रतेः अनुवादिका बेंगलूरुतः नागरत्ना हेगडे प्रवाचकस्तु विद्वान् नवीन भट्टः उप्पिनपत्तनं भागग्रहणाय धन्यवादाः